आरम्भं कुर्मः वा? वयम् अत्र नन्दिकेश्वरकाशिकायाः विषये दिनत्रयं चर्चां कृतवन्तः। अद्य चतुर्थदिनमस्ति। अत्र वेदान्तदृष्ट्या माहेश्वरसूत्राणां व्याख्यानं करोति। व्याकरणदृष्ट्या माहेश्वरसूत्राणां व्याख्यानविषये वयं किञ्चित् जानीमः, किन्तु अत्र वयं पश्यामः वेदान्तशास्त्रदृष्ट्या माहेश्वरसूत्राणां व्याख्यानम् अत्र भवति। अत्र तदर्थं महेश्वरः 14 सूत्राणि उक्तवान्। तदनन्तरं नन्दिकेशः तस्य व्याख्यानं कृतवान्। तत्र 26 कारिकाः सन्ति। 26 कारिकाणां पुनः उपमन्युः इति महर्षिः गद्यरूपेण तस्य व्याख्यानं रचितवान्। नन्दिकेश्वरेण कीदृशव्याख्यानं कृतमस्ति तदनुसृतं वयं तदनन्तरम् उपमन्युमहर्षिणा अपि किं किं कृतम् इति पश्यन्तः स्मः। एवं ह्यः पर्यन्तं वयम् अयुण् इति एकमेव सूत्रं वयं व्याख्यानं कृतवन्तः, किन्तु चिन्ता नास्ति, इतः परं शीघ्रं वयम् अग्रे गन्तुं शक्नुमः। कारणं तत्र प्रथमसूत्राणि वयं किञ्चिदपि न जानीमः इति कारणेन वयं तादृशरीत्या कृतवन्तः। विषयस्य अस्माकं सम्बन्धः भवेत् खलु, तदर्थं तत्र प्रथमतया स्तुतिः अस्ति, तस्यापि अर्थविवरणं वयं कृतवन्तः। तदापि एकवारम् उक्त्वा वयम् अग्रे गच्छामः। नृत्यावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। वयं सम्पूर्णतया एतस्य विवरणं दृष्टवन्तः। अनन्तरं वयम् अग्रे गत्वा एतानि सूत्राणि अपि वयं दृष्टवन्तः। अत्र सर्वत्र सूत्रेषु अन्त्यवर्णचतुर्दशं धात्वर्थं समुपादिष्टं पाणिन्यादिष्टसिद्धये एतदपि वयं दृष्टवन्तः। अकारो ब्रह्मरूपः स्यात् निर्गुणः सर्ववस्तुषु चित्कलामिं समाश्रित्य जगद्रूप उनीश्वर एतदपि वयं दृष्टवन्तः। एतस्य विवरणमपि वयं दृष्टवन्तः। अकारः सर्ववर्णाग्र्यः प्रकाशः परमेश्वरः आद्यमन्त्येन संयोगात् अहमित्येव जायते एतस्यापि विवरणम् अभवत्। अकार एतस्य विवरणमपि वयं दृष्टवन्तः। सर्वं परात्मकं पूर्वं ज्ञाप्ति मात्रमिदं जगत् ज्ञाप्तेर्बभूव पश्यन्ति मध्यमा वाक् ततः स्मृता एतदपि वयं दृष्टवन्तः। वक्त्रे
विशुद्ध्य चक्राख्ये वैखरी सा मता ततः सृष्ट्याविर्भावमासाद्य मध्यमावाक् समामता। एतस्मिन् विषये अपि वयं दृष्टवन्तः। मध्यमावाक् कथं भवति तावत्पर्यन्तं वयं दृष्टवन्तः। अत्र अग्रिमः श्लोकः अस्ति। अकारं सन्निधीकृत्य जगतां कारणत्वतः इकारः सर्ववर्णानां शक्तित्वात् कारणं गतं। पश्यतु, अकारम् अनन्तरम् इकारः। अकारः कारणमस्ति, इकारं कार्यमस्ति इति तस्मिन् श्लोके विवरणं करोति। तत्र चित्ररूपेण वयं शीघ्रम् अवगन्तुं शक्नुमः। अर्धनारीश्वरसङ्कल्पः ततः एव आगतः। वस्तुतया एकः एव अस्ति सः। अकारम् इकारं द्वयमपि मेलयति चेदेव एषः अस्ति किल। एतस्य शरीरे अर्धभागम् अकारम् अर्धभागम् इकारम् इति अर्थः नास्ति। सम्पूर्णतया अकाररूपेण भवति अथवा सम्पूर्णतया इकाररूपेणापि भवति। द्वयमपि एकत्र एव भवति इति अर्थः। अनन्तरं सर्वस्यापि अर्थः तत्र लिख्यते। तदानीं वयं पश्यामः। जगत्स्रष्टुमभूदिच्छा यदा ह्यासीत् तदा भवत् कामबीजमिति प्राहुर् मुनयो वेदपारगाः। तत्र पश्यतु, जगत् स्रष्टुमभूदिच्छा, जगतः सृष्टिकरणीया इति इच्छा अभवत्। कुत्र इच्छा अभवत्? इच्छायाः कारणं किम्? एतत् सर्वं पृथक् पृथक् वा इति सर्वं चिन्तनीयं। जगत् अहमेव स्वयं जगत् भवतु इति चिन्तितवान् इत्येव तत्र व्याख्यानं करोति। इच्छा अपि तदेव। सः एव तस्य एव इच्छया, इत्युक्ते सः एव इच्छा, सः एव परब्रह्म, सः इच्छा अभवत्, इच्छापि सः एव। अनन्तरं किम् अभवत्? मायारूपेण तस्य परिवर्तनम् अभवत्। मायारूपेण परिवर्तनं भूत्वा किम् अभवत्? तद् व्याप्तम् अभवत्। जगत्स्रष्टुमभूदिच्छा यदा ह्यासीत् तदा भवत् कामबीजमिति प्राहुर् मुनयो वेदपारगाः। अत्रत्य तत्त्वम् एतावदेव अस्ति। केनापि कारणेन इच्छायाः कारणं न वदति। तत्र इच्छा अभवत्। इच्छा एकशिलाखण्डरूपेण यदा इच्छा जले पतति निश्चलमस्ति किल। तत्र यदा शिला पतति तत्र भिन्न भिन्न सृष्टिः भवति। एतदेव अन्यरीत्या अत्र वदति। अन्ततो गत्वा एतानि सर्वाणि चित्राणि कुत्र लयं प्राप्नुवन्ति? जले एव लयं प्राप्नुवन्ति। कुतः अभवत्? जलतः एव अभवत्। तत्र सर्वमपि एकमेव इति वदति। पश्यतु, तस्य अर्थस्य अवगमनार्थं नन्दिकेश्वरेण अत्र कीदृशव्याख्यानं क्रियते इति वयं पश्यामः। तत्र सर्वत्रैकारस्यैव स्वतन्त्रतात्माः अकारम् इति। जगत् स्रष्टुमिति उक्तं च स्वप्रकाशपरमात्मवस्तुनो दृश्यमानजगतः सिसृक्षया कामतः परशिवप्रकाशितं कामबीजम् इदमेव निश्चितम् इति। बीजं बिन्दुद्वयारूढं सार्धयोनिस्वरूपकं महाकामकलारूपमात्मानं चिन्तयेत् प्रिये इति तत्र तस्य प्रमाणमस्ति। पश्यतु, तत्र सर्वतो
सर्वत्रैकारस्यैव अत्र सर्वत्र आकारस्यैव स्वतन्त्रतामाह एकारम् इति न तत्र सर्वत्र अकारस्य एव स्वतन्त्रतामाह अकारम् इति पश्यतु अकारम् इति अस्ति तत्र अत्र सर्वत्र अकारस्यैव स्वतन्त्रताम् आह इत्युक्ते एवम् उक्तम् इत्यर्थः स्वतन्त्रता सर्वत्र स्वतन्त्रतया अस्ति इति वर्णः कः अस्ति तत्र अकारः अकारः एव इत्युक्ते परमात्मा एव अकारः एव परमशिवः अथवा परब्रह्म इति कुत्र उक्तं प्रथमसूत्रस्य व्याख्यानसन्दर्भे एव उक्तं खलु अकारः इत्युक्ते परमशिवः तत्र वदति पश्यतु तत्र सर्वत्र अकारस्यैव स्वतन्त्रताम् आह अकारम् इति अकारमेव स्वतन्त्रमस्ति जगत् स्रष्टुमिति इच्छा तत्र जगत् भवतु अहमेव स्वयं जगदिव परिणामं प्राप्नोमि इति सः चिन्तयति तत्र किम् अस्ति तत्र किमपि सम्भवति वा परमात्मनि किमपि न भवति मायाकारणेन द्रष्टुः मायाकारणेन वयं चिन्तयामः एतद् भिन्नं जातम् इति अस्माकम् अन्तरङ्गे एव विद्यमान परमात्मतत्त्वं मायारूपेण किं भवति सृष्टं भवति तत्र उक्तं च कथं स्वप्रकाशपरमात्मवस्तुनो दृश्यमानजगतः सिसृक्षया सिसृक्षा इत्युक्ते किं स्रष्टुम् इच्छा सिसृक्षा सृष्टिः भवतु इति इच्छया स्वप्रकाशपरमात्मवस्तुनो दृश्यमानजगतः सिसृक्षया किं भवति कामतः परमशिवप्रकाशितं कामबीजम् इदमेव निश्चितम् परमशिवः एव मायारूपेण किम् अभवत् सृष्टमभवत् व्याप्तमभवत् त्रयमपि एकमेव इत्यर्थः निश्चितम् इति बीजं बिन्दुद्वयारूढम् अनन्तरं सार्धयोनिस्वरूपकं महाकामकलारूपमात्मानं चिन्तयेत् प्रिये इति शैव आगमे स्यात् तत्र एवं भगवान् परमशिवः एव पार्वत्याः समीपम् अथवा प्रियायाः समीपम् एवं विवरणं करोति बिन्दुः एव किं सम्भवति तत्र स्फोटः सम्भवति बिन्दुः किमस्ति तत्र अकारः इति बिन्दुः अस्ति किल अकार इति बिन्दुः किं किं भवति मध्ये अकारः अस्ति इति चिन्तयतु मध्ये अकारः अनन्तरम् एकः त्रिकोणः तदनन्तरम् एकः त्रिकोणः भवन्तः श्रीविद्या चक्रं दृष्टवन्तः स्युः तत्र मन्त्रशास्त्रे श्रीविद्यारूपेण एव एतस्य वर्णनं कुर्वन्ति मध्ये विद्यमानबिन्दुः अकारः अथवा परमशिवः अथवा ओम् इति वदतु तदपि वक्तुं शक्यते किन्तु बिन्दुः अस्ति सः ततः त्रिकोणे कति बिन्दवः भवन्ति अनेकबिन्दवः भवन्ति रेखा सर्वं बिन्दुः एव किन्तु त्रिकोणरूपं प्राप्तव्यं चेत् त्रिषु स्थानेषु बिन्दवः आवश्यकः किल तत्र एकं ब्रह्म एकं विष्णु एकं शिवः तत्र भगवान् शिवः इति जातः तत्र किल तत्र अकार इकार मकार अकार उकार मकार अकार उकार
मकाररूपेण मध्ये विद्यमान बिन्दुः कथमभवत् त्रयम् इकार इति मायाकारणेन स्पष्टमस्ति इति चिन्तयामि चित्रं खलु मध्ये विद्यमान बिन्दु अथवा परा इति शब्दः किल मध्यमां गच्छति पश्यन्तीं गच्छति मध्यमां गच्छति वैखरी भवति किन्तु तस्य पुनः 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 व्याप्तिः भवति कथं व्याप्तिः भवति इति अग्रिमश्लोकेषु सः विवरणं करोति अत्र एतावदेव वदति अकारः एव उकाररूपेण व्याप्तं भवति अकारः भिन्नः उकारः भिन्नः इति नास्ति तत्र कथं व्याप्तं भवति इकारमिति मायया शक्ति का अस्ति तत्र इकारशक्तिः अस्ति स्पष्टमस्ति अकारः एव इकाररूपेण उकारमिव सर्वत्र व्याप्तं प्राप्नोति इति वदति चेत् अक्षराणां मध्ये अपि वयं तत् द्रष्टुं शक्नुमः अग्रे यदा गच्छामः किं वदति इति सम्यक् अवगच्छामः अकारो ज्ञाप्तिमात्रं स्यादिकारश्चित्कलामता अकारो विष्णुरित्याहुर् अकारो विष्णुरित्याहुर्व्यापकत्वान्महेश्वरः अकारं तत्र ज्ञानमस्ति इकारं माया अस्ति उकारं व्याप्तिः अस्ति अवगतम् ज्ञानम् इति वदतु अथवा परमेश्वरः इति वदतु तत्र कोऽपि दोषः नास्ति अस्मिन् श्लोके अथवा माहेश्वरसूत्रे अयुन् इति स्थाने अकारः किमस्ति अकारः ज्ञानम् इति स्थानं प्राप्नोति ज्ञानमेव परमात्मा अस्ति किल ज्ञानेन एव कैवल्यं भवति ज्ञानं भवति चेत् कैवल्यं सम्भवति अवगतम् तस्मात् इकारं किमस्ति तत्र माया अस्ति उकारं किमस्ति व्याप्तिः अस्ति विष्णुः अस्ति इत्यर्थः पश्यतु अत्र किं वदति इति उक्तमेव दृढयति यद् पूर्वम् उक्तं तदेव पुनः दृढं करोति इति उपमन्युः वदति अकार इति अकार एव किं किमस्ति इकारः अपि अकार एव उकारः अपि अकार एव अत्र दृढं करोति उकार इति उव्यापकत्वेन न ईश्वरः आसीत् इत्यर्थके उनीश्वर इत्यत्रेति भावः उनीश्वर इति वदति अत्र अकारं विना एतत् सर्वं न भवति इति उक्तमस्ति मूलं किमस्ति अकारः एव अस्ति मूलं किमस्ति ब्रह्म एव अस्ति मूलं किमस्ति परा एव अस्ति अवगतम् परा इति यत् चैतन्यमस्ति अथवा अकारम् इति एषः वर्णः अस्ति किल अथवा ओम् इति यः नादः अस्ति सः एव मूलमस्ति ततः किं भवति शक्तिः तत्र किमस्ति भिन्नभिन्नस्फोटः भवति किल एक बिन्दु मध्ये कथं स्फोटः भवति कापि शक्तिः भवेत् किल किल एक वस्तु अस्ति मम हस्ते तत्र स्फोटः भवितव्यः चेत् तस्य उपरि कापि शक्तिः भवेत् शक्तिः बहिस्तात् अस्ति वा न शक्तिः अपि अकारः एव अकार इति वस्तु स्वयमेव किम् अभवत् स्फोटः अभवत् स्फोटकारणेन किम् अभवत् इकार इति शक्तिकारणेन एव स्फोटः अभवत् इति उक्तम् उकार इति तद् व्याप्तम् अभवत् इत्युक्ते विष्णुरूपेण सर्वत्र व्याप्तम् अभवत् इत्यर्थः अत्र पश्यतु तस्य उदाहरणानि अपि अत्र ददाति ऋक् सर्वेश्वरो मायां मनोवृत्तिमदर्शयत्
तामेव वृत्तिमाश्रित्य जगद्रूपमजीजनत् वृत्तिवृत्तिमतोरत्र भेदलेशो न विद्यते चन्द्रचन्द्रिकयोर् यद्वत् यथा वागर्थयोरपि स्वेच्छया स्वस्य चिच्छक्त्यौ विश्वोन्मीलिता यसौ वर्णानां मध्यमं क्लीबं वर्णद्वयं विदुः। अत्र किं वदति? पूर्वतनसूत्रस्य इतोपि स्पष्टीकरणम् अपि करोति। अनन्तरं ऋलक् इति सूत्रस्यापि कथनमस्ति। अत्र ऋलक् इत्युक्ते ऋलक् सर्वेश्वरो मायां मनोवृत्तिमदर्शयत्। सर्वेश्वरः अनन्तरं माया। र इत्युक्ते सर्वेश्वरः, लृ इत्युक्ते मायां मनोवृत्तिमदर्शयत्। कथं? भिन्न भिन्न व्याख्यानानि तत्र वयं कर्तुं शक्नुमः। तत्र ऋ इति वर्णः, लृ इति वर्णः सर्वे ब्रह्म इति अस्ति किल? ब्रह्म इत्युक्ते नपुंसकलिङ्गे अस्ति किल? मनः इत्यपि संस्कृते नपुंसकलिङ्गे अस्ति। तस्मादेव वदति ब्रह्म अनन्तरं मनः इति द्वयमपि नपुंसकत्वे अस्ति इति कारणेन अत्र ऋ इति सर्वेश्वरो मायां मनोवृत्तिमदर्शयत् तामेव वृत्तिमाश्रित्य जगद्रूपमजीजनत्। तामेव वृत्तिम् आश्रित्य, मनोवृत्तिम् आश्रित्य किमभवत्? जगद्रूपम् अभवत्। एतत् सर्वं कथं सम्यक् अवगन्तुं शक्नुमः इत्युक्ते अस्माकम् अन्तरङ्गे अस्माभिः चिन्तनं करणीयम्। एतानि अक्षराणि किल, एते वर्णाः अस्माकम् अन्तरङ्गे कथं कथं परिवर्तनं प्राप्नोति। अकारम्, इकारम्, उकारम्, ऋकारम्, लृकारम् किल? तत्र अस्माकं व्याकरणदृष्ट्या वदामः चेत् लृ इति एकवर्णः एव अस्ति, किन्तु अत्र व्याख्याने लृ इत्यपि र अस्ति, लृ इत्यपि वदन्ति। तत्र पश्यामः व्याख्याने तदस्ति। तामेव वृत्तिमाश्रित्य जगद्रूपमजीजनत्। अस्माकं परातः मध्यमारूपं कथं प्राप्नोति, मध्यमातः अनन्तरं परातः पश्यन्तीरूपं कथं प्राप्नोति, ततः मध्यमारूपं कथं प्राप्नोति, ततः वैखरीरूपं वक्त्रे कथम् आगच्छति, वक्त्रतः तद् मुखतः तद् बहिर्कथं गच्छति, मुखतः गमनानन्तरम् अन्ये एकस्य आकाशे इत्युक्ते कर्णे कथं तद् गत्वा पतति, तत्र आकाशतः पुनः तद् कथं वायुरूपं प्राप्नोति, कथम् अग्निरूपं प्राप्नोति, कथं जलरूपं प्राप्नोति, कथं पृथिवी भवति, कथं पुनः अपि सृष्टि भविष्यति। इत्युक्ते पुनः तद् अन्नं भवति किल, पृथिवीतः अन्नं भवति, औषधयः भवन्ति, अन्नम् औषधयः पुनः मनुष्यः घातति किल, मनुष्यः यदा घातति तदानीं तस्य रेतः इति भवति मनुष्यस्य अन्ते। यः मनुष्यः औषधं सस्यानि अथवा धान्यानि स्वीकृत्य खादन्ति, अन्नं यः स्वीकरोति, सर्वस्य आधारः तस्मात् पृथिवी अस्ति खलु। पृथिवीतः एव लम् इति पृथिव्याः बीजं तदपि अत्र वदति। लम् ततः आरभ्य अनन्तरं कथं जले प्रथमसृष्टिः भवति, आपः तत्रैव सृष्टिः भवति। वम् इति तस्य बीजं, तत्र एव सृष्टिः भवति।
ततः सृष्टिः पुनः बहिरागच्छति पुनः कथं वाक् एवं परिणमति अक्षराणि एव अत्र सर्वत्र कार्यं करोति अवगतम् वेदाः तस्य वाक् इति प्राधान्यं किं वेदसूक्तानां प्राधान्यं किम् एकैकसूक्तस्यापि प्राधान्यं वयम् अक्षराणां सृष्टिद्वारा अस्माकम् अन्तरङ्गे कीदृश एनर्जी तदुत्पादयति इति वयं पश्यामः चेत् कीदृश विद्युत् कुत्र किम् अक्षरं वदति चेत् चलति इति पश्यामः चेत् सम्यक् अवगन्तुं शक्नुमः अग्रे अग्रे किञ्चित् अस्माकं स्पष्टं भवति यदा काख गाखाङ्ग अथवा किं वदामि हैवन ट्रिलण ञमङ्गणनं तत् सर्वं वदति किञ्चित् किञ्चित् अतः आगच्छति किल इदानीं परब्रह्म माया अनन्तरं व्याप्ति किल आ इ उ तदेव उक्तवन्तः तस्मात् अनुभवः नास्ति इति कारणेन प्रमाणानि दृष्ट्वा वयम् अङ्गीकुर्मः आम् एवमेव इति किन्तु यदा पञ्च इन्द्रियाणि आगच्छति अथवा पञ्चभूतानां प्रति आगच्छति कर्मेन्द्रियाणां प्रति आगच्छति तदानीम् अस्माकं किञ्चित् किञ्चित् अवगमनं भवति ओ एतत् सत्यमस्ति एतत् अक्षरम् अत्र कार्यं करोति इति वयम् अवगन्तुं शक्नुमः वास्तविकतया इदानीम् अकारस्य परायहमेव तस्य स्थितिः अस्ति वयं कथम् अवगन्तुं शक्नुमः अस्माभिः ऊहः करणीयः खलु यदा अग्रे गमनसमये वयम् अवगच्छामः अन्यश्लोकानाम् अर्थसमये तावत् एतस्य अवगमनं न भवति कारणम् एतदेव पश्यामः वृत्तिवृत्तिमतोरत्र भेदलेशो न विद्यते चन्द्रचन्द्रिकयोर्यद्वत् यथा वागर्थयोरपि पश्यतु तत्र चन्द्रः चन्द्रिका तस्य मध्ये कोऽपि भेदः अस्ति वा चन्द्रः इत्युक्ते एकप्रकाशमानवस्तु अस्ति किल तस्य प्रकाशः एव चन्द्रिका किल चन्द्रतः यः प्रकाशः आगच्छति सः एव चन्द्रः प्रकाशः नास्ति चेत् चन्द्रः अस्ति वा चन्द्रिका नास्ति चेत् चन्द्रः अस्ति वा वयं वदामः किल न अद्य पौर्णमी नास्ति चन्द्रं वयं न पश्यामः चन्द्रः नास्ति वा चन्द्रस्य किं न पश्यामः वयं रश्मयः वयं न पश्यामः प्रकाशं वयं न पश्यामः प्रकाशस्य सान्निध्ये एव वयं चन्द्रम् अवगच्छामः किल प्रकाशः एव अस्माकं दृष्टे चन्द्रः नो चेत् चन्द्रः एव नास्ति इति वयं चन्द्रः चन्द्रिका तयोः मध्ये अस्माकं दर्शने कोऽपि भेदः नास्ति अन्यदपि एकं वदति वागर्थयोरपि किल कालिदासः उक्तवान् किल वागर्थाविव सम्पृक्त वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरः इत्युक्ते के तत्र पार्वती अर्थः परमेश्वरः वाक् वाक् अस्ति चेदेव अर्थः अस्ति अर्थः अस्ति चेदेव तद् वाक् भवति सत्यं वाक् अर्थः एक वेड् अस्ति तस्य मीनिङ्ग् एतद्वयं पृथक् कर्तुं शक्नुमः वा वेड् इत्यस्य किल वाक् इत्यस्य अन्ते विद्यमानशक्तिः एव का अर्थः किल आगच्छतु इति अहं वदामि आगच्छतु इति वाक् अन्तः तस्य शक्तिः अस्ति इति कारणेन एव जनाः किम् अवगच्छन्ति आगच्छतु इति वदति चेत् आगच्छन्ति नो चेत् आगच्छतु इति वदति चेत् धावितुं शक्यते किल
किमर्थं न धावति? वाक् अर्थसम्बन्धः तादृशः अस्ति। तस्मादेव कविः एव ऋषिः इति वदति किल? न ऋषिः कविः इति एकवाक्यमस्ति संस्कृते। कालिदासस्य सर्वं प्रतिप्रयोगं वयं पश्यामः चेत् अवगन्तुं शक्नुमः ऋषित्वं तेषाम् अन्तरङ्गे अस्ति। ततः एव कवित्वम् आगच्छति। तद् नास्ति चेत् कविः भवितुं न शक्नोति। वयं जानीमः, डिक्षनरी सम्पूर्णं जानीमः, तानि सर्वाणि पदानि स्वीकृत्य स्थापयामः चेत् कविता न भवति। कविता इति पोयम् इति वयं वदामः किल? कुतः सृष्टं भवति तत्? अन्तरङ्गतः सृष्टं भवति, परातः सृष्टं भवति कविता। स्वस्य अन्तरङ्गे चलनं भवेत् खलु? यत्किमपि दृश्यं दृष्ट्वा यदा अहं हिमालयं पश्यामि अथवा यदा वाल्मीकिः प्रप्रथमम् एकस्य क्रौञ्चमिथुनस्य दुःखं दृष्टवान्, तस्मिन् समये तस्य अन्तरङ्गे करुणा इति विकारः अस्ति इति कारणेन किल? करुणामयः अस्ति इति कारणेन तस्य अन्तरङ्गतः किम् अभवत्? एकसृष्टिः जाता। तस्य नाम एव प्रथमकविता। वयं श्रुतवन्तः किल वाल्मीकेः कथा, यत् क्रौञ्चमिथुनादेकमवधीः काममोहितम् इति। सः एव तस्यैव अद्भुतम् अभवत् इति वदति। कथं छन्दोबद्धपदानि मम अन्तरङ्गतः बहिरागतम् इति सः अद्भुतं, तस्य अद्भुतम् अभवत्। सः एवं न चिन्तितवान् एतस्मिन् छन्दसि अहम् एवम् अक्षराणि योजयामि, तदानीं मम एषः अलङ्कारः भवति, एवं कविता भवति इति न, एवं सृष्टिं न करोति। स्वाभाविकसृष्टिः किल? प्रकृतिमध्ये, नेचर् मध्ये अथवा निसर्गे एकं पुष्पं विकसते इति चिन्तयेत्। एकस्य पुष्पस्य विकासः भवति किल? तादृशपुष्पं भवान् किमपि करोतु, निर्माणं कर्तुं शक्नोति वा? किमर्थं न शक्नोति? तादृशपुष्पस्य निर्माणार्थम् अस्माभिः किं करणीयं? बीजस्य आरोपणं करणीयम्। तत्र सस्यं भवेत् किल? सस्यस्य वर्धनं करणीयं। स्नेहेन, प्रीत्या, आनन्देन तस्य कृते जलं दातव्यम्, उर्वा दातव्य, यद्यद् आवश्यकं तत्सर्वं दातव्यं तस्य कृते। तदा एव कालान्तरे सस्यम् उपरि उपरि आगच्छति। वयं वक्तुं न शक्नुमः अहं जलं ददामि, अहम् अन्य वस्तूनि ददामि, तेन कारणेन एव तस्य वर्धनं भवति वा? तेन कारणेन एव बीजम् उद्घाट्य सस्यम् उपरि आगच्छति वा? भूमौ अहं स्थापितवान्, तत्र अहं जलसेचनमपि कृतवान्, मया कृत जलसेचनकारणेन एव बीजस्य अन्ततः अङ्कुरं बहिरागतं वा? अदृष्टं किमपि तत्र कार्यं करोति किल? वयं द्रष्टुं न शक्नुमः। तादृशी कापि शक्ति भूमेः शक्तिः स्यात्। भूमिदेवा देवता इति वयं वदामः, भूमिदेवी किल? अहं 10 बीजानि आरोपयामि चेत् 10 बीजानि अपि न आगच्छन्ति। भूमिदेव्याः शक्तिः, जलदेवस्य शक्तिः, बीजे विद्यमानजीवः किल? यः तस्य परिलालनं करोति तस्य सेवा, एतत् सर्वं मिलित्वा तत्र एक पारस्पर्यं सञ्जायते। तेन पारस्पर्येण एव, तेन त्यागेन एव, तेन समर्पणेन एव, तेन यज्ञेन एव तत्र एकवस्तु जन्म प्राप्नोति। सस्यस्य न, मनुष्यस्य अपि जन्म एवमेव खलु?
एकः पुत्रः पुत्रस्य प्राप्ति अथवा पुत्र्याः प्राप्ति इत्युक्ते केवलम् एकः पुरुषः एकः महिला चिन्तयति चेत् न पर्याप्तम् अदृष्टानि बहूनि कारणानि तत्र कार्यं कुर्वन्ति एतत् सर्वं यदा मेलयामः तदा एव तस्य नाम एव त्यागः अथवा यज्ञम् इति वयं वदामः तेन कारणेन एव अत्र अस्मिन् लोके किमपि सम्भवति अत्र पश्यतु अक्षरस्य एव सा शक्तिः वाक् उपरि विद्यमान सा शक्तिः कथं कथं परिणमति इत्येव अत्र वदन्तः सन्ति अत्र वाक् अर्थयोः विषये अहं यदा उक्तवान् तदा एव अहम् एतादृशविवरणं कृतवान् खलु स्वेच्छया स्वस्य चिच्छक्त्यौ विश्वमुन्मीलयत्यसौ वर्णानां मध्यमं क्लेबं लृ वर्णद्वयं विदुः अत्र किम् इति वदति अत्र स्वेच्छया एव मम इच्छया एव अथवा परमात्मन व्यष्टिरूपेण पश्यामः चेत् मम इच्छा समष्टिरूप पश्यामः चेत् परमात्मनः इच्छा किल जीवात्मा परमात्मा भेदः तत्रैव वस्तुतः भेदः नास्ति तदपि अग्रे बोधयन्ति किन्तु अवगमनसन्दर्भे वयं किं चिन्तयामः अहं यदा उन्मेषं करोमि जगदस्ति निमेषं करोमि जगत् नास्ति एवमेव परमात्मनः स्वेच्छया स्वस्य चिच्छक्तौ अनन्तरं विश्वमुन्मीलयत् असौ किं भवति वर्णानां मध्यमं क्लीबम् अनन्तरं लृ वर्णानां मध्यमं क्लीबं लृ वर्णद्वयं विदुः लृ इति वर्णद्वये अपि एवमेव ऋकारम् इत्युक्ते किमस्ति परब्रह्म अस्ति ऋकारम् इत्युक्ते किमस्ति माया अस्ति एतयोः विचारेण एतयोः स्वस्य उन्मीलन निमीलन कारणेन किल एकं तत्र किमस्ति परब्रह्म एकं जगत् इति चिन्तयतु माया तस्य वास्तविकतया तस्य एतस्य कोऽपि भेदः अस्ति वा कोऽपि भेदः नास्ति लृ मनोवृत्तिः तदेव अत्र वदति मनसः चन्द्रस्य बहु प्राधान्यमस्ति किल तदर्थमेव तदेव उदाहरणं तत्र दत्तमस्ति पश्यतु वयम् अत्र विवरणमपि पश्यामः ऋलिक् सर्वेश्वरो मायां मनोवृत्तिमदर्शयत् तामेव वृत्तिमाश्रित्य जगद्रूपमजीजनत् ननु सर्ववेदान्तेषु परमेश्वर एक इति निश्चितत्वान् मयाम् ईं चित्कलां समाश्रित्य जगद्रूपो अभूदित्युक्ते अद्वैतहानिर्जायेते इत्याशंक आह पश्यतु अत्र वदति अहं वदामि इति चिन्तयतु ततः एतत् अभवत् इति अहं वदामि चेत् किल किं भवति तदपि अस्ति एतदपि अस्ति किल एकवस्तुतः एतस्य जन्म भवति इति वदति चेत् द्वन्द्वमागतं किल तदा मम किं भवति मम कथने किं भवति अद्वैतस्य विपरीतं भवति मम कथनं तस्मात् तद् नास्ति इति वक्तुमेव लृगिति ऋ इत्यपि लृ इत्यपि उक्तमस्ति ऋ परमेश्वरः लृ मायाख्यां मनोवृत्तिः क अदर्शयत् ऋलक् ऋलृक् इति अस्ति किल तत्र क द्रष्टुमेव न शक्यते अवशेषं किमस्ति ऋ परमेश्वरः स्पष्टं वदति लृ मायाख्याम् इत्युक्ते आख्याम् इत्युक्ते माया इति वदति
वस्तुतया लृ अपि परमेश्वरः एव, ऋ अपि परमेश्वरः एव। किन्तु अत्र किमर्थमेवं वदति? ऋ इति परमेश्वरः लृकारेण मायारूपेण सृष्टिः अभवत् इति अत्र बोधयति। मनोवृत्तिः अदर्शयत्। तामेव आश्रित्य स्वेच्छया जगज्जनयामासेत्यर्थः। उत्तमं, जगज्जनयामासेत्यर्थः। तामेव आश्रित्य स्वेच्छया, तामेव आश्रित्य, तं न, तामेव आश्रित्य इत्युक्ते कामाश्रित्य? लृ किल, मायाम् एव आश्रित्य स्वेच्छया, स्व इच्छया एव इकारमागतं तत्र खलु। स्वेच्छया किं कृतवान्? जगज्जनयामासेत्यर्थः। जगज्जनयामास, जगत् सृष्टम् अभवत्। ऋ परमेश्वर इत्यत्र पश्यतु, वृथा ऋ परमेश्वरः इति सः न उक्तवान् किल। यदा नन्दिकेशः वदति, नन्दिकेशः प्रमाणं न वदति। किमर्थं नन्दिकेशः प्रमाणं न वदति? नन्दिकेशः साक्षात् परमेश्वरस्य स्वरूपमेव खलु। तस्य व्याख्याने अन्यस्य प्रामाण्यं तेन वक्तव्यं नास्ति। भगवतः मुखादेव सः श्रुतवान्। किं श्रुतवान्? मुखाद् वा डमरुतः वा भगवतः समीपतः एव किं श्रुतवान् सः? माहेश्वरसूत्राणि। माहेश्वरसूत्राणां 26 कारिकारूपेण यदा नन्दिकेशः लिखितवान्, तस्मिन् सन्दर्भे नन्दिकेशः तत्र प्रमाणानि न सूचयति। किन्तु उपमन्युमहर्षिः यदा तस्य व्याख्यानं करोति तदा ऋ इत्युक्ते परमेश्वरः इति केवलं वदति चेत् न पर्याप्तं। तस्य प्रामाण्यं कुत्र? वेदे कुत्र अस्ति, उपनिषदि कुत्र अस्ति इति वक्तव्यं। तस्मात् सः वदति ऋ परमेश्वरः, लृ मायाख्या मनोवृत्तिः क अदर्शनात् पठितवन्तः। ऋ परमेश्वरः इत्यत्र ऋतं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् इति श्रुतिप्रमाणम्। पश्यतु, ऋतं ऋतं ऋ इति अस्ति किल, सत्यं परं ब्रह्म एतत् सर्वमेकमेव। पुरुषं कृष्णपिङ्गलम् इति सर्वं। ऋतम् इत्युक्ते ऋ इति ऋकारः भवतु, अथवा ऋतम् इति अस्ति किल, ऋतं भवतु एकस्य ऋतम्, अथवा सत्यम् इति वदतु, ट्रूत् इति यदस्ति तद्, परं परा इत्यस्ति अथवा अन्तिमम् इत्यर्थः। तदपि परम् इत्युक्ते श्रेष्ठम्, अन्तिमम् इति तस्य अपि अर्थः अस्ति। ब्रह्म एतत् सर्वमपि पुरुषः इति वदतु। एतत् सर्वं किं? वेदस्य श्रुतिवाक्यमस्ति, तस्मादेव ऋकारम् एवमस्ति इति तेन उक्तम् इति श्रुतिप्रमाणं। तं तद् पदार्थं परं ब्रह्म ऋ सत्यमित्यर्थः। श्रुत्यन्तरमपि अन्यदपि अस्ति, अन्यश्रुति अपि अस्ति। सो अकामयत बहुस्यां प्रजायेय इति। किमस्ति अन्यश्रुति? सः अकामयत, तस्य काम अभवत्। किमर्थं? बहुस्याम् इति। एकोऽहं बहुस्याम इति वदति किल, बहु अहं बहु भवामि, प्रजायेय, प्रजारूपेण पुनः पुनः जनरेशन् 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 रूपेण अथवा भिन्न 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 वस्तुरूपेण अहं व्याप्तिं प्राप्नोमि इति स्वयमेव चिन्तयति इति अन्यश्रुतिः वदति। श्रीतन्त्रेऽपि अन्यदपि वदति। श्रीतन्त्रे एवमस्ति, मत्तो ह्यभून् मनोरूपं लृकार परमेश्वरी। पश्यतु, लृकारस्यापि वक्तव्यं किल, लृ इति अस्ति तत्र। मत्तो मम समीपतः एव, मत्तः एव ह्यभूत्। किम् अभूत्? मनोरूपं, मम मनोरूपमेव लृकारः। लृ इत्युक्ते मनः इति उक्तमस्ति। तस्मादेव क्लीबाक्षरम् इति उक्तं तत्र। मनः इति क्लीबं किल। लृ इति किमर्थं क्लीबम् इति वदति? क्लीबम् इत्युक्ते
पुरुषः अपि न महिला अपि न इति नपुंसकलिङ्गे इत्यर्थः तत्र अक्षरे अपि पुल्लिङ्गाक्षराणि स्त्रीलिङ्गाक्षराणि नपुंसकलिङ्गाक्षराणि इति सन्ति तत्र वदति किमर्थम् एतत् नपुंसकाक्षरम् अभवत् मत्तो ह्यभूत् मनोरूपं लृकारः परमेश्वरी मत्तः एव तस्याः उत्पत्तिः जातः तस्मात् सा भिन्ना अहं भिन्नः इति नास्ति इति लृ वर्णौ यथा तादात्म्यम् आपपन्नौ तथेत्यर्थः एतयोः तादात्म्यविषये द्वयमपि समानमेव इति वर्णनम् अत्र कृतवन्तः अनन्तरं वृत्तिवृत्तिमतोरत्र भेदलेशो न विद्यते एतत् पठितवन्तः किल चन्द्रचन्द्रिकयोर्यद्वत् यथा वागर्थयोरपि स्वेच्छया स्वस्य चिच्छक्त्यो विश्वमुन्मीलयत्यसौ वर्णानां मध्यमं क्लीबं वर्णद्वयं विदुः तमाह भेदलेशः इति वास्तवः इत्यर्थः तदाह तद् भेदलेशः इति अत्र किमपि भेदः नास्ति इति वर्णयित्वा अग्रिमसूत्रं प्रति गच्छति एवम् इति पश्यतु इदानीं किञ्चित् अस्माकम् अवगमने भवति एवं मायैश्वरात्मैक्यविज्ञानं सर्ववस्तुषु साक्षित्वात् सर्वभूतानां स एक इति निश्चितं पश्यतु ए इति अक्षरं स्वीकरोतु संस्कृते ए इति दीर्घाक्षरमस्ति दीर्घाक्षरस्य निर्माणं कथम् अभवत् आ अधिकम् इ किल आ अधिकम् इ योजयति चेत् किं भवति ए रमा ईश्वरः रमेश्वरः किल आ अथवा रमा ईशः रमेशः किल आ इ आ प्लस् इ भवति चेत् ए भवति एतावत् पर्यन्तं वयं पठितवन्तः किम् आ इत्युक्ते किं परमेश्वरः किल इ इत्युक्ते किं देवी इत्युक्ते माया किल आ इ इत्युक्ते शक्ति आ इत्युक्ते परब्रह्म परमेश्वरः आ इ योजयति चेत् ए इति एकमेव भवति कियत् सम्यक् भवति इति पश्यतु पूर्वं यत्र विवरणं कृतं तत् सर्वमपि अत्र योजयति ए इति अक्षरे आ इति इ इति पृथक् दृश्यते वा ए इति यदा अक्षरं वयं पश्यामः तत्र द्वयं पृथक् नास्ति एकमेव अस्ति तत्र किल द्वयमपि योजयति चेत् किं भवति एकत्वं प्राप्नोति तत्र आ इत्यपि न दृश्यते इ इत्यपि न दृश्यते अथवा आ अपि दृश्यते इ अपि दृश्यते सत्यम् एतद्द्वयमपि योजयति चेत् किं भवति ए इति अक्षरं भवति पश्यतु ए ओङ् इति स्थाने मायैश्वर्यात्मैक्यं माया ईश्वरः ईश्वरः कः अस्ति अत्र अकारं माया का अस्ति इ मायैश्वरात्मैक्यं विज्ञानं तदेव ततः अस्माभिः अवगन्तव्यम् इत्यर्थः एवम् इति सूत्रं किमर्थं लिखितवान् परब्रह्म अनन्तरं माया कथम् आ परब्रह्म भवति इ शक्ति भवति इति सर्वं भवद्भिः चिन्तनीयं सर्वम् उक्तमस्ति पूर्वम् एतत् सर्वं वाक् उच्चारणेन सह बहु बन्धः अस्ति आ इति कुतः भवति इ इति कुतः आगच्छति ए इति कुतः आगच्छति इति पश्यतु तदानीम् अवगन्तुं शक्नुमः एकैकस्य स्थानसमये ए इति अस्माभिः वक्तव्यं चेत् कण्ठस्य तालोः द्वयोः अपि समान आवश्यकता अस्ति किल अ इति अकारस्य इतः आगमनं
इ इति तालुत इचुयेषानां तालुः इ इति ततः आगमनं वयं यदा कदापि उक्त्वा पश्यामः ए इति उक्त्वा पश्यामः सूक्ष्मतया ए उक्त्वा पश्यतु तयोः द्वयोः अपि योजनम् आवश्यकं किन्तु पृथक् स्थानं वक्तुं शक्नोति वा न शक्नोति ए इत्यस्य एव एकं स्थानं नास्ति स्थानद्वयमपि योजयति तदेव अक्षरशास्त्रे किल तादृशमेव मन्त्रशास्त्रे अकारस्य स्थानम् इकारस्य स्थानं सर्वस्वराणां स्थानं कण्ठे अस्ति तत्र आ ए इति यदा मिलति ए इति आगच्छति तत्रापि मन्त्रशास्त्रदृष्ट्या अथवा अक्षरशास्त्रं मन्त्रशास्त्रं वयं सामान्यम् एकमेव किन्तु व्याकरणशास्त्रे केवलम् अक्षराणां विषये न किल तादृशदृष्ट्या अपि पश्यामः अथवा आध्यात्मिकदृष्ट्या परब्रह्मदृष्ट्या किल पश्यामः आ ए इति योजयति प्रथमं तद् प्राक्टीस् कृत्वा अवगन्तव्यम् ए इति कुतः आगच्छति इति साधना करणीया बहु सम्यक् परीक्षणं कुर्मः चेदेव अवगन्तुं शक्नुमः बहूनि कार्याणि अस्माकं शरीरे बहुविधचलनानि सन्ति खलु वयम् अवगन्तुं न शक्नुमः तदर्थम् इदानीम् आधुनिकरीत्या उपकरणानि स्थापयित्वा बहूनि कार्याणि वयम् अवगच्छामः किल इदानीं हृदयस्य स्पन्दनम् अवगन्तव्यं चेत् स्टेथोस्कोप् स्थापयित्वा ते अवगच्छन्ति पूर्वं कथमासीत् नाडी इति वदति किल अस्माकं हस्ते अत्र एवं स्वीकृत्य गणनां कृत्वा ते करेक्ट् वदन्ति कथमस्ति इति एकैकविज्ञानं तत् किल तादृशमेव सूक्ष्मतया यदा अवलोकनं करोति तदानीं वयम् अवगन्तुं शक्नुमः आ इति कुतः आगच्छति आ इति स्थानं कुत्र केवलं स्थानं पश्यामः चेत् न पर्याप्तं प्रयत्नः कः तदपि न पर्याप्तं तत्रत्य अग्नि का अग्नि इत्युक्ते किम् तस्य आरम्भरूपबीजम् अकारस्य अकारस्य आगमनस्य कारणचिन्तनं तत्र करणीयं तत्र अपि किं भवति तत्रापि अत्रापि अकारस्य इकारस्य यत्र कुत्रापि मन्त्रशास्त्रपर्यन्तं भवन्तः दृष्ट्वा पश्यन्तु व्याकरणशास्त्रदृष्ट्या पश्यतु अथवा अन्य स्वराणां योजनसन्दर्भे सङ्गीतशास्त्रदृष्ट्या पश्यतु किल तत्र नादः इति यदा भवति तत्र सर्वत्रापि अकार इकारयोः योगः यत्र भवति तत्र एकारः भवति इत्यर्थः तत्र एव वदति परब्रह्मशक्ति तयोः ऐक्यमेव अत्र सूचयति एतद्वयं भिन्नं भिन्नं नास्ति इति एकारेण सूचयति सर्ववस्तुषु एवमेव वयं प्रपञ्चं यदा पश्यामः अथवा अहं मम शरीरं यदा पश्यामः अन्यत् यत्किमपि पश्यामः एकपुष्पे मयि च अकारमपि इकारमपि अस्ति तत्रापि अकारम् इकारमस्ति इत्युक्ते परब्रह्म माया तेन कारणेनैव तत् सृष्टं किल ममापि सृष्टिः तेन कारणेनैव किल एतयोः ऐक्यं सूचयति किं सूचयति एकारः साक्षित्वात् सर्वभूतानां स एक इति निश्चितं पश्यतु स एकारः यदा भवति सः एकः एव तत्र पुनः द्वन्द्वं नास्ति इत्यर्थः तत्र पश्यतु अत्र विवरणं करोति ननु जनयामास इत्युक्ते जन्यजनकभावेत् अद्वैतहानिः स्यादित्याशङ्कया तत् सृष्ट्वा तदेवानुप्रविशतीति श्रुतिम् आश्रित्याः एवं मायैश्वर्येति पश्यतु श्रुतिमध्ये अस्ति एवं
मायैश्वर्येति मायैश्वर्येति इत्युक्ते कः अर्थः तत्र माया अस्ति आत्मा अस्ति केन कारणेन ननु जनयामास इत्युक्ते जन्यजनकभावात् भावे अद्वैतहानिः जन्यं जनकं किल जन्यम् इत्युक्ते यद् जन्म प्राप्तं तद् जनकम् इत्युक्ते यः जननं कारयति जननं करोति किल जन ततः एतद् जन्म प्राप्तम् इति वदति जन्यजनकभावः पिता पुत्रः इति जन्यजनकभावः ततः एतद् अभवत् इति वदति चेत् तत्र किम् अद्वैतहानिः भवति खलु इदानीम् अकारतः इकारशक्त्या उकारम् अभवत् इति वदति चेत् अथवा अकारतः इकारम् अभवत् इति वदति चेदपि किं भवति जन्यजनकभावः भवति तत्र अद्वैतस्य हानिः भवति सादित्याशङ्क्य तत् सृष्ट्वा एव तदेवानुप्रविशति इति तदेव प्रविशति कुत्र एकारे एकारस्य सृष्टिः यदा भवति तदानीम् अकार इकारमेव एकारं भवति तत्र भिन्नं किमपि नास्ति इति वदति एवं माहेश्वरेति अनन्तरं जन्यजनकत्वं च स्वस्यैव तद्रूपेण वर्तमानत्वादिति नाद्वैतहानिः तेन कारणेन तत्र अद्वैतहानिः नास्ति अकारो आकाराभ्यां निष्पन्नप्रमाणरूपेण इकारेण सगुण निर्गुणयोरैक्ये बोधिते तेनैव दृष्टान्तेन सर्वत्रैक्यबुद्धौ द्वैतनिरासो ध्वनितः अत्र वदति अनन्तरम् आकार ईकारमस्ति किल तत्र अका आ इ ऊण इत्येव उक्तं किल किन्तु अग्रिमसूत्रं पश्यतु ए ओम् अनन्तरम् ऐ औच् इति अस्ति किल तत्र पश्यतु आकारोकाराभ्याम् अकारोकाराभ्यां निष्पन्न प्राणरूपेण ऐकारेण सगुण निर्गुणयोरैक्यो बोधिते तेनैव दृष्टान्तेन सर्वत्र ऐक्यबुद्ध्यौ किं भवति द्वैतनिरासो ध्वनितः अत्र द्वैतं न भवति तत्र वृद्धिविषये अपि वयं पश्यामः अग्रे वृद्धिविषये इत्युक्ते एवम् ऐ औच् विषये अपि ऐ इति कथम् आगच्छति समष्टिव्यष्टिभेदेन पूर्ववर्णयुत द्वितीयस्य तद्युत तृतीयस्य च समन्वयबोधकमिदं सूत्रम् अक्षरात्मकः इ मायायुक्तः सन् प्रज्ञानस्वरूपः प्रज्ञानात्मा सर्ववस्तूनाम् एकत्वाद् अद्वैतोपपत्तिः न नानात्वं जन्यजनकत्वं च स्वयं प्रविश्य तद्रूपेण वर्तत इत्यर्थः वडबीजन्यायेन च पूर्वसूत्रद्वय जनितवर्णपञ्चकमेव सकल जगत् कारणम् इति प्रागुक्तम् पश्यतु अत्र कानिचन उदाहरणानि वदन्ति वडबीजन्यायेन स्वयं प्रविश्य तद्रूपेण वर्तत एकस्य अन्तः एकं स्वयं प्रविश्य द्वयमपि मिलित्वा एकरूपेण भवति अकारमपि इकारमपि अकारम् इकारं योजयति चेत् किं भवति ए भवति किल अनन्तरम् अकारं वकारं योजयति चेत् किं भवति ओकारं भवति किल एतत् द्वयमपि कथमस्ति एकम् एकस्य अन्तः प्रविश्य द्वयमपि मिलित्वा एकरूपम् अभवत्
अत्र वदति उदाहरणार्थम् एतद् वेदान्तशास्त्रे बहु प्रसिद्ध उदाहरणमस्ति वटबीजन्यायेन वटवृक्षः अस्ति वटवृक्षः इत्युक्ते बेनियन् ट्री वटवृक्षस्य सूक्ष्मबीजे सम्पूर्णवटवृक्षः अस्ति किल नो चेत् वटवृक्षस्य बीजं स्थापयामः चेत् ततः नारिकेलवृक्षस्य उत्पत्तिः न भवति वटवृक्षस्य बीजतः वटवृक्षः एव भवति तस्य अर्थः कः वटवृक्षस्य बीजे एव वटवृक्षः अस्ति द्वयमपि भिन्नं नास्ति वटवृक्षः बहिस्तात् आगत्य वटबीजे न भवति तस्य वर्धनकाले वटवृक्षस्य बीजे एव सः वृक्षः आसीत् इत्यर्थः किल तदेव वटबीजन्यायेन पूर्वसूत्रद्वयजनितवर्णपञ्चकमेव अनन्तरं किमस्ति सकलजगत्कारणम् इति प्रयुक्तं सकलजगत्कारणमपि किमस्ति पञ्चवर्णाः अ इ उ ऋ लृ एते वर्णाः इति उक्तम् अनन्तरं पश्यतु उत्तरसूत्रवर्णानामपि तस्मादेव सम्भवः समष्टिव्यष्टिभेदेषु पूर्ववर्णयुतद्वितीयस्य पूर्ववर्णयुततृतीयस्य च समन्वयबोधकमिदं सूत्रम् समन्वयबोधनमप्येकत्वेन उक्तम् अत्राप्यपरत्वे सर्ववेदसम्मतत्वं च तथा च सनकदक्षिणामूर्ति संवाद महावाक्य विवरणे अन्यत्र सनकः अनन्तरं दक्षिणामूर्ति द्वयोः परस्पर सम्भाषणे अपि एतत् कार्यम् उक्तवन्तः एतत् सर्वम् एकमेव भिन्नं नास्ति इति शृणुत्वं सावधानेन चतुर्णामपि साम्यता वेदानां च महाभाग चतुष्काणामिहोच्यते ब्रह्मशब्देन यद्वस्तु तत्त्वज्ञानमिदीरितं प्रज्ञानं ब्रह्म तस्मात् ब्रह्मास्म्यहं ततः तद्ब्रह्म सर्वसाक्षीति तत्त्वमस्येव तत्त्वतः अन्यत्वारणत्वया अयमात्मेत्यपि वर्ण्यते अत्र किम् उक्तमस्ति सनकदक्षिणामूर्ति सम्भाषणे एवमुक्तं वाक्यचतुष्टयमपि वाक्यचतुष्टयं किं किम् अहं ब्रह्मास्मि तत्त्वमसि अयमात्मा ब्रह्म प्रज्ञानं ब्रह्म एतत् सर्वमपि एकमेव तत्त्वमसि तत् त्वम् असि इति वदतु अहं ब्रह्म अस्मि इति वदतु किल अयम् आत्मा ब्रह्म इति वदतु प्रज्ञानं ब्रह्म इति वदतु सर्वस्यापि अर्थः समानः एव चत्वारि वाक्यानि अपि वेदे वदति अनुभववाक्यानि एतस्य अर्थविवरणं करोति चेत् अनुभवः न भवति अनुभूति प्राप्तव्य एतत् कथम् एकमेव अस्ति इति तादृशमेव अकार इकार उकार अनन्तरं ऋकार लृकार पञ्चवर्णाः अपि एकमेव अस्ति वस्तुतया सर्वमपि अकारः एव अस्ति अकारः अकारे तस्य अन्तः एव विद्यमानशक्त्या उकाररूपेण विश्वम् अभवत् इत्येव तत्र सर्वत्र उक्तमस्ति ऋकार लृकारेण तस्य साधुत्वमपि उक्तम् इदानीम् अत्र चतुर्वेदवाक्यानामपि प्रामाणिकरूपेण तदुक्तम् अनन्तरम् अग्रे ऐ औच् तदपि तदेव कार्यमस्ति पश्यतु
ऐ औच् ब्रह्मस्वरूपः सन् जगत् स्वान्तर्गतं ततः इच्छया विस्तरं कर्तुम् आविरासीन् महामुनिः किल अ इत्यस्य विस्तारं करोति चेत् किं भवति आ विस्तारं कुत्र करणीयम् उच्चारणे अ आ आ ए इति दीर्घमेव अस्ति आ ए भवति चेत् किं भवति ऐ इति भवति आ ओ भवति चेत् किं भवति औ इति भवति किल अत्र अग्रे वदति ऐकारमस्ति बीजं तत्र यदा समष्टिरूपेण वयं पश्यामः सर्वस्य बीजमस्ति ऐ इति भवति अथवा औकारेण औकारस्य पुनः भिन्नरूपमेव ओङ्कारः इति आगतः किल अत्र आ ओ ओकारमेव ओङ्कारम् इति अभवत् किल लेखनेपि वयं द्रष्टुं शक्नुमः तस्य साम्यं लेखने न द्रष्टव्यम् उच्चारणे ततः ओम् इति आगच्छति तस्मात् औ इति यथा स्वीकरोतु आ प्लस् ओ औ आ प्लस् ए ऐ ऐं बीजम् इति अस्ति किल कस्मिन् मन्त्रे ऐं बीजम् अस्ति यत्र कुत्रापि देव्याः मन्त्रं स्वीकृत्य पश्यतु ऐं क्लीं सौं ह्रीं भद्रकाಳ್यै नमः इति काळीबीजमस्ति किल केवलं न श्रीविद्याबीजं पश्यतु सर्वत्र ऐम् इति आरम्भः अस्ति ऐम् एव बिन्दु मध्ये विद्यमानबिन्दु समष्टिरूपेण प्रपञ्चस्य सृष्टिः यदा वयं पश्यामः जगत् सम्पूर्णं पश्यामः तस्मात् ऐम् अथवा ओम् इति तत्र वदति तस्य विवरणमपि पश्यामः ऐ औच् ब्रह्मस्वरूपः सन् जगत् स्वान्तर्गतं ततः इच्छया विस्तरं कर्तुम् आविरासीन् महामुनिः पश्यतु स्वात्मभूतस्य परमेश्वरस्य जगत्कारणत्वं कथमित्याशङ्क्याः ऐ औच् इति समग्रविश्वस्य परमेश्वरस्य परब्रह्मणः यदा व्याप्तिः भवति ततः जगत् सृष्टं भवति इति अत्र बोधयति ततः स्वान्तर्गतं जगत् विस्तारयितुम् इच्छुः ऐ ज्ञान शक्तियुक्त इति अतः पूर्वसूत्रगत एव सः अकार ओकार दीर्घयोगस्यैव ऐकारत्वम् एकत्वं च औकारत्वं च सम्प्रज्ञानस्वरूप परमेश्वरयोः यः सा पूर्वसूत्रगत एव अकारदीर्घस्य उकारदीर्घस्यैव योगे औकारत्वं यः स प्रज्ञानात्मा मायाशपलितः स एकारो यः स आ ई आ उ इत्याविर्भावो उक्तः उक्तं चेश्वर विमर्शिन्यां तस्मिन् पुस्तके किम् उक्तमस्ति अकारेकारोकाराणां ह्रस्वदीर्घाणां संयोगात् सर्वसम्भूतिरिष्यत् इति इच्छया जगत् विस्तारयितुम् उद्युक्तः इत्यर्थः अत्राह प्रणवेन जगद्व्याप्तं मायायाम् अवतिष्ठते इति ज्ञानोत्तमे एवं तत्तद् समुदायानां 13 वर्णात् शिवादि प्रकृत्यन्तानाम् उद्भवः पश्यतु 13 वर्णतः एव किं किम् उद्भवति इति इदानीम् अत्र उक्तवन्तः इत्युक्ते कियत् पर्यन्तम् अभवत् ऐ औच् पर्यन्तम् इदानीम् एकारम् औकारम् इत्युक्ते तत्र
आ ए इति दीर्घयोजनकारणेन अभवत् यदा एकारस्य उक्तं तदेव अत्र प्रपञ्चस्य विषये वदति परब्रह्मणः मायास्वरूपेण मिलित्वा जगत् सृष्टिविषये अत्र वदति व्यष्टिविषये चिन्तयति चेत् किम् अस्ति तत्र एकमेव किल अकार इकार एकारमभवत् इति तदेव अत्र अकार सर्वत्र परब्रह्मरूपम् एकमेव आ एव खलु अत्र अकार औकारं चेत् कीदृशमागतं व्याप्तिविषये गतं तद् किल वकारम् उकारं तत्रैव सम्बन्धः किल अकारस्य इकारस्य शक्तिविषये सम्बन्धः किल अकारस्य आकारस्य ईकारस्य किं भवति ऐ इति आगच्छति शक्तिबीजं भवति देवी किल उ औ इत्युक्ते किं भवति ओकारः भवति ओङ्कारः भवति ततः कः भवति विष्णुरूपं प्राप्नोति अथवा परब्रह्मरूपमेव इति चिन्तयतु व्याप्तिमध्ये अपि परमशिवः एव सृष्टिमध्ये अपि परमशिवः एव सर्वत्र मूलं किमस्ति किमक्षरमस्ति अकारम् अस्ति खलु अ आ अ ए अ इ ए आ इ ऐ किल एकं व्यष्टि एकं समष्टि एवमेव वा अथवा ओ किल तत्रापि तदेव सूचयति तावदेव तत्र अयुं ऋलिक् एयम् अयौच् पर्यन्तम् इदानीम् उक्तवन्तः प्रकृतिपुरुषविवेकम् उत्तरत्र कथयत्यस्मिन् सूत्रे उपहारत्वेन पठितम् अत्र ह्रस्व दीर्घप्रभेद चतुर्दश स्वराणाम् एव संकीर्तनं चतुर्दश भुवनं चतुर्दश चक्रं चतुर्दश प्रकाराणाम् इति निष्कर्षः चतुर्दश भुवनम् इत्युक्ते किम् किल ओम भूः भुवः स्वः महः जनः तपः सत्यम् अनन्तरम् अतलं वितलं सुतलं रसातलं तलातलं पातालम् एवं चतुर्दश भुवनानां पश्यतु अथवा किम् उक्तमस्ति अत्र चतुर्दश अक्षराणि अस्माकम् अन्तरङ्गे चक्रेषु विद्यमान अक्षराणि तानि अक्षराणि पश्यन्तु अनन्तरम् एतत् सर्वमपि मूलं किमस्ति अच् अस्ति इत्यर्थः हल् विषये अग्रे वदति तस्य व्याख्यानं भिन्नभिन्नग्रन्थेषु अस्ति तदेव अत्र वदति तव मन्त्रं महेशानि मम रूपं त्वमेव हि पश्यतु तव मन्त्रं महेशानि मम रूपं त्वमेव हि मम रूपम् अपि भगवानेव भवानेव तव मन्त्रमपि मयि एव अस्ति किल तव मन्त्रमेव एतत् शरीरं तव मन्त्रमेव मम शब्दः चतुर्दशात्मकं चक्रं स्वरचक्रमिति ईरितं तत्र चक्रेषु चतुर्दशचक्रम् इति यद् वदति तादृशेकसङ्कल्पः अस्ति मन्त्रे तत्र पश्यतु अत्र कण्ठे विद्यमानचक्रे विशुद्धिचक्रे चतुर्दश अक्षराणि अपि भवन्ति इत्युक्ते स्वराक्षराणि अ आ इ ई उ ऊ ऋ ऋ लृ लृ इत्यपि अत्र वदति तद् वेदस्य कारणेन स्यात् लृ लृ अनन्तरम् ए ओ ऐ औ एतावन्ति अक्षराणि अम् अ इति विसर्गः भवति किल विसर्गः अनुस्वारः अनन्तरश्लोके किं वदति त्रयोदशात्मकं तुर्याम् आवयोर्मन्त्रमम्बिके उच्छूनकाले बिन्दूनां
उच्छूनकाले बिन्द्वात्मा तस्मादक्षरसम्भवः पश्यतु बिन्दु आत्मा अक्षरम् एतत् सर्वमपि त्रयोदशात्मकं तुर्याभावयो तुर्याम् आवयोर्मन्त्रम् अम्बिके हे अम्बिके आवयोः मन्त्रं किमस्ति त्रयोदशात्मकम् एतानि अक्षराणि एव कस्य अक्षरस्य कीदृशी शक्तिः अस्ति तत्र किम् अस्ति आकाशगुणमस्ति वा भूमेः गुणः अस्ति वा अग्निगुणमस्ति वा जलगुणमस्ति वा तद् दृष्ट्वा अस्माभिः स्थापनीयम् उच्छूनकाले बिन्द्वात्मा तस्मात् अक्षरसम्भवः बिन्दुस्फोटनमात्रेण वर्णानां च समुद्भवः तस्मात् आकाशमुख्यानि भूतानि समजायत अग्रे सूत्रेषु यद् वदति तद् श्लोकरूपेण अत्र अस्ति स्फोटनमात्रेण बिन्दोः स्फोटः यदा अभवत् वर्णानां च समुद्भवः ततः एव वर्णाः अभवन् तस्मात् आकाशमुख्यानि ततः किम् अभवत् आकाशः अनन्तरं वायुः अनन्तरम् अग्निः अनन्तरम् आपः अनन्तरं भूमि एतानि भूतानि समजायत अनन्तरं बिन्दुश्रीचक्रराजस्य परब्रह्मात्मका स्थितिः चतुर्दशात्मकः पश्चात् चक्राकारेण सम्भवः उत्पन्नभुवनान्यत्र चतुर्दशेति पश्यतु तत्र सम्पूर्ण श्रीविद्याविषये वदति बिन्दुश्रीचक्रराजस्य परब्रह्मात्मकस्थितिः चतुर्दशात्मकः पश्चात् चक्राकारेण सम्भवः उत्पन्नभुवनान्यत्र चतुर्दशेति एतत् सर्वमपि प्रपञ्चं कुतः अभवत् एकबिन्दुतः अभवत् बिन्दुतः स्फोटः अभवत् स्फोटतः आ इ उ इति अभवत् आ इ उ ऋ इति अभवत् अनन्तरम् अकारस्य आकारम् इकारस्य ईकारम् उकारस्य ऊकारम् इति दीर्घम् अभवत् ऋकारस्य ऋकारम् इति अभवत् तदनन्तरं किम् अभवत् आ इ उ इति अभवत् आ इ योजयित्वा ए अभवत् अनन्तरम् आ ओ योजयित्वा उ अभवत् किल औ ओ अभवत् आ ई योजयित्वा ऐ अभवत् आ ओ योजयित्वा औ अभवत् एतानि चतुर्दश अक्षराणि वयं पश्यामः चेत् सर्वमपि एक अक्षरतः एव आगतः किल सर्वत्र परमात्मा अस्ति किमस्ति सर्वत्र अकारमस्ति तस्मादेव भगवान् उक्तवान् अक्षराणां मकारोऽस्मि इति भगवान् उक्तवान् इति वयं पठितवन्तः किल वयम् अग्रे गच्छामः नो चेत् एतत् कुत्रापि न भवति इति कारणेन हयवरट् इति अस्ति भूतपञ्चकमे तस्मात् तत्र ध इति आगच्छति सन्धिकारणेन ह द ह इति सर्वं सन्धि योजयित्वा ध याव ध्व इति अभवत् किल यावरण इति अभवत् तदपि सन्धिकारणेन नो चेत् सूत्रं किमस्ति ह य व र ट हयवरट् महेश्वरात् भूतपञ्चक एतस्मात् पञ्चभूतानाम् उद्भवः अभवत् कुतः एतानि अक्षराणि तत्र हयवरट् तस्मादेव पश्यतु माहेश्वरसूत्रे वस्तुतः अक्षरमाला क्रमेण वदति चेत् कथं वक्तव्यमासीत् काख काखग इति वक्तव्यं किल अच् अनन्तरं किं सूत्रं वक्तव्यमासीत् हल् इति उक्तम् अच्युत्युक्ते हयवरट् इति सूत्रम् आगतं तत्र किमर्थं हयवरट् इति सूत्रम् उक्तम् इत्युक्ते एतस्य केवलम् अक्षरविषये अथवा भाषाविषये न प्राधान्यं भाषाविषये प्राधान्यमस्ति नास्ति इति न
तत्र ते वदन्ति व्याकरणशास्त्रे वदन्ति हकारस्य द्विवारम् उपयोगं करोति किमर्थं तत्र प्रक्रिया तेषां तद् साधनार्थम् इति ते वदन्ति तत्र अत्र वेदान्तदृष्ट्या वयं पश्यामः चेत् भूतपञ्चकमेतस्मात् नन्दिकेशः वदति एतेन कारणेन एव तत्र हयवरट् इति सूत्रम् अग्रे अस्ति अयुण् ऋलिक् एयोम् अयौच् हयवरट् ककारं सर्वं न आरब्धं सः ह य व र ततः एव किम् उद्भवति इति वदति व्योमवायुम्बुवन्याख्य भूतान्यासीत् स एव हि एकपदच्छेदं करोति सरलम् अवगच्छामः व्योम आकाशः वायु अनन्तरम् आकाशः वायुः अग्निः अनन्तरं जलं पृथिवी अत्र नास्ति पृथिवी विषये उक्तं नास्ति अग्रे वदति अत्र वदति हकारात् व्योमसंज्ञं च यकारात् वायुरुच्यते अत्र स्पष्टतया वदति हकारात् आकाशः किल हकारात् व्योमसंज्ञम् अनन्तरं यकारात् वायुः रकारात् अग्निः वकारात् किं भवति जलम् इति सृष्टिः भवति अत्र चित्रे किमर्थमेवम् उक्तमस्ति आकाशः आकाशस्य सिम्बल् अस्ति पुष्पं यदा तन्त्रशास्त्रे पूजा विधिमध्ये पञ्चोपचारपूजायां यदा जल गन्ध पुष्प धूप दीपम् एतानि पञ्चवस्तूनि उपयोगं करोति पञ्चभूतानां प्रतीकरूपेण जलस्य स्थाने जलमेव गन्ध चन्दनं पृथिवी स्थाने कारणं पृथिवी गुणमस्ति गन्धवती पृथिवी तस्मात् चन्दनं पृथिवी स्थाने अनन्तरम् अग्निस्थाने अग्नि एव दीपमेव अनन्तरम् आकाशस्थाने पुष्पम् उपयोगं करोति वायुस्थाने धूपस्य उपयोगं करोति तस्मादेव एतानि चित्राणि अत्र चत्वारि वस्तूनि कारणं पञ्चमम् अग्रे एव वदति भूमिविषये तस्मात् अस्मिन् स्तोत्रे किमस्ति तदेव अत्र उक्तमस्ति हकारम् इत्युक्ते आकाशः यकारम् इत्युक्ते वायुः वकारम् इत्युक्ते जलं रकारम् इत्युक्ते अग्निः सङ्गीतशास्त्रे अपि वयं किञ्चित् अध्ययनं कुर्मः चेत् नादशास्त्रमस्ति किल तत्र वयम् अवगन्तुं शक्नुमः तत्र एका कथा अस्ति किल तान्सन् इति एकः महान् गायकः आसीत् अक्बर् काले अक्बर् महाचक्रवर्ती यदा आसीत् तदानीं तान्सन् कीदृशः गायकः आसीत् इति वदति इत्युक्ते अग्निबीजं सः विस्तारं करोति चेत् रकारस्य रम् इति तस्य श्रुति स्थापयित्वा नादलय सः स्थापयित्वा सः तस्य गानालापनं करोति चेत् वर्तिकायां स्वयमेव अग्निः ज्वलति अक्बर् काले आसीत् सः अक्बर् महाभागेन अपि लिखितमस्ति एव तान्सन् तादृशः गायकः अस्ति इति तादृशवैभवमस्ति तस्य इति तत्र कथा अस्ति तान्सन् एकवारम् अक्बर् एकवारं पृच्छति तान्सन् समीपं महोदय भवान् एतावत् सुन्दरं गायति मेघवर्षिणी रागस्य भवान् विस्तारं करोति चेत् वृष्टिः भवति किल भवान् अग्निबीजस्य विस्तारं करोति चेत् वर्तिकायाम् अग्निः आगच्छति एवं चेत् भवतः अपि एकः गुरुः भवति किल भवतः गुरोः गीतम् अहं श्रोतुम् इच्छामि किं करणीयम् इति पृच्छति तदा तान्सन् वदति मम गुरुः कुत्रापि न आगच्छति कोऽपि आह्वयतु सः कुत्रापि न आगच्छति किन्तु अक्बर् बहु आग्रहं प्रकटयति
तदा तान्सेन् वदति न आगच्छति। तदा अक्बर् बहु महाराजास्मि इति अहङ्कारं प्रकटयति। सर्वमपि तस्य कृते यावन्ति किं सैन्यानि आवश्यकानि अथवा किं यात्रानिमित्तं कीदृशानि यानानि आवश्यकानि सर्वविध आदरभावेन तम् एकवारं राजभवनं प्रति आनयतु इति वदति। सः उक्तवान् यत्किमपि भवान् ददातु सः न आगच्छति। अक्बर् वदति अहं तस्य गीतं श्रोतुम् इच्छामि एकवारं, किं करणीयं? तदा सः वदति सः यत्र अस्ति तत्र अस्माभिः गन्तव्यं, भवान् कुत्र अस्ति तत्र सः न आगमिष्यति किल। विद्या यत्र अस्ति तत्र अस्माभिः गन्तव्यम् अन्विष्य, माम् अन्विष्य मम गृहं प्रति विद्या न आगच्छति। तदेव तत्र बोधयति सः तान्सेन्। तदानीम् अक्बर् वदति गच्छामः इति वदति। तदा वदति भवन्तं पश्यति चेत् सः न गायति एव। भवान् राजप्रौढी सर्वविध अहङ्कारं स्वीकृत्य तस्य पुरतः गत्वा उपविशति चेत् सः न गायति एव। तस्मात् किं कर्तुं शक्नुमः? तदा तान्सेन् वदति प्रति पौर्णमिदिने सः वने एक लघुमन्दिरमस्ति, सम्पूर्णतया नाशः अभवत्। तत्र केवलं पुरातनविग्रहमस्ति। प्रति पौर्णमिदिने मम गुरुः तत्र आगत्य उपविश्य गायति। अर्धरात्रौ सः तत्र आगच्छति। तदानीं वयं तत्र गत्वा दूरे कुत्रापि गोप्यस्थाने स्थित्वा तस्य गीतं शृणुमः इति वदति। एवं तौ द्वौ अपि गच्छतः गीतं शृणोति। द्वौ अपि न अवगच्छतः कथं प्रातःकालः अभवत् इति। इत्युक्ते समयः कालः एव नास्ति किल। एतादृशसङ्गीते अथवा एतादृश उत्तमकार्ये ध्याने वयं लयं प्राप्नुमः चेत् अक्षरे नादे सङ्गीते यदा लयं प्राप्नुमः तत्र कुत्र कालः भवति? कालः एव न गच्छति अग्रे। किन्तु जनाः दृष्टवन्तः प्रकाशः अभवत्। तौ द्वौ गुरुः कुत्रापि गतवान् उत्थाय। तौ द्वौ अपि ततः प्रत्यागमनसमये तयोः प्रत्यागमनसमये अक्बर् तान्सेन् समीपं पृच्छति, महोदय भवान् अपि बहु सम्यक् गायति, भवान् सर्वमपि जानाति, भवान् वर्तिकायां दीपं ज्वालयति अथवा वृष्टिम् आनयति गीतं गीत्वा, किन्तु अहं न जानामि भवतः गुरुः यदा प्रथम रागस्य विस्तारः कृतः ततः आरभ्य अन्तिमक्षणपर्यन्तम् अहं न जानामि अहं कुत्र आसं, कस्मिन् लोके आसं। तादृशी एक अनुभूतिः अनुभवः भवतः गीतश्रवणसमये न भवति। तस्य कारणं किम् इति अहं चिन्तयन् आसम् इति अक्बर् वदति। तदा तान्सेन् वदति, हे महाराज तस्य कारणम् अन्यत् किमपि न, अहं भवतः कृते गायामि, मम गुरुः ईश्वरस्य कृते गायति। अवगतं किल। तावानेव भेदः। अस्माकमपि अध्ययने सः एव भेदः। वयम् एतानि सर्वाणि कार्याणि समर्पणबुद्ध्या ईश्वरपूजा इव त्यागबुद्ध्या सर्वम् उत्तमकार्यार्थं जनानाम् आनन्दः भवतु इति विचिन्त्य वयं पठामः पाठयामः चेत् अस्माकं सर्वमपि अस्माकम् अन्तरङ्गतः आगच्छति। नो चेत् पुस्तके यदि यत् उक्तं तस्य व्याख्यानं वयं कर्तुं शक्नुमः। कुत्र कण्ठपाठं बहूनि सूत्राणि अथवा अन्यत् किं किं पठित्वा मस्तके स्थापितमस्ति तत्सर्वं वक्तुं शक्नुमः। यदा नन्दिकेशस्य मुखात् 14 सूत्राणां श्रवणे एतादृशकारिकाः आध्यात्मिकचिन्तनं कथम् आगतं तत् दृष्ट्वा उपमन्युमहर्षेः हृदयतः तस्य विस्तारः कथम् आगतं, समग्रप्रपञ्चतः कथं सृष्टिः भवति इति एतादृशवर्णनं केवलम् अक्षराणि स्वीकृत्य
कस्मिन् शास्त्रे भवति तस्मात् अस्माभिः अपि चिन्तनीयं पठनसन्दर्भे अथवा पाठनसन्दर्भे एतस्य उपयोगसन्दर्भे अत्यन्तविनयः आवश्यकः कदापि अहङ्कारेण अस्माभिः एतस्य उपयोगः न करणीयः तत्र शास्त्रस्य नाशः भवति संस्कृतमपि तदेव संस्कृतस्य उपयोगः कदापि बिस्नेस् निमित्तं न भवेत् कदापि स्वस्य नाम्नः प्रसिद्धिनिमित्तं न करणीयम् अस्माभिः यावत् शक्यं संस्कृत अध्ययनम् अध्यापनम् अस्माकं ऋषयः यदा कृतवन्तः अस्माकं परम्परायां विद्यमानाः अस्माकं ज्येष्ठाः कथं कृतवन्तः तादृशरूपेण वयं कुर्मः तदर्थं भवतु अस्माकं नन्दिकेश्वरकाशिकायाः अध्ययनम् इति उक्त्वा अद्यतनवर्गः परमेश्वरस्य पादकमलयोः समर्प्य वयं विरमामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 सर्वेषां शुभं भूयात्।